भोगो छात्राः वैयाकरण सिद्धांत कौमुद्याम हल संधो संस्कर्ता इति शब्दस्य विवेचनम्। सोम कर्ता इति स्थिते संपरिभ्याम करो तो भूषण इत्यनेन सुराग में अनुबंध लोपे सोम स्वकर्ता इति जाते समसुति इति सूत्रेण मकारस्य रुत्वे अनुबंध लोपे कृते स र स्वकर्ता इति जाते। अत्रानुनासिकः पूर्वस्य तुबा इत्यनेन इति सूत्रेण विकल्पेन रकारात् पूर्वस्यानुनासिकत्वे कृते सं र स कर्ता इति जाते। अस्मिन् पक्षे जस्मिन् पक्षे अनुनासिकत्वं नास्ति तत्र अनुनासिकात् परो अनुस्वारः इति सूत्रेण अनुस्वारे सं र स कर्ता इति रूप जाते। अखरवसाणयो विसर्जनीयः इति सूत्रेण रेफस्य विसर्गे कृते सं स कर्ता स स्वकर्ता इति जाते। अविसर्जनीयस्य सः इति सूत्रेण विसर्जनीयस्य सत्वे प्राप्ते तथा बासरी तेनेन विकल्पेन विसर्जनीयस्य विसर्जनीये प्राप्ते इहो भयत्रापि प्रवाद्य संपुंकानां सो वक्तव्यः इति वार्तिकेन विसर्गस्य सत्वे कृते संस्कर्ता संस्कर्ता इति रूपद्वयं सिद्धम्। संस्कर्ता तथा संस्कर्ता इति रूपं द्वयं सिद्धम्। अत्र तु भाष्यमतानुसारेण अर्थात समोबाल्लोप में के इति भाष्य वचनेन मकारस्य विकल्पेन लोपे अलोपस्यापि सप्रकरणत्वात् अनुनासिकात् परो अनुनासिकात् परो अनुस्वार इति सूत्रेण अनुस्वारे अत्रानुनासिकः पूर्वस्य तुबा इत्यनेन अनुनासिके च कृते एक मकारम् न एक सकारकं रूपं भवति तथा संस्कर्ता इति रूपद्वयं सिद्धम्। अस्तु उभयोः पक्षयोः अनति च इति सूत्रेण सकारस्य द्वित्वे कृते त्रिसकारकमपि रूपद्वयं सिद्धं भवति। अथ अयोगबाहानां अनुस्वारस्यापि अचत्वं सिद्धमेव ततश्च अनति च इति सूत्रेण प्राप्तिः अस्ति एव इति बोध्यम्। अनुनासिकवतां त्रयाणां स्वरः
खयः इति ककारस्य द्वित्वे खर रूपाणि भवति, खर रूपाणि भवन्ति। अयोगवाहानाम अयोगवाहानाम अनुस्वार विसर्ग जिह्वा मूलियो पद्मानीयमानाम अकारोपरि सर्ख चौपाठात अनुस्वारस्यापि अस्त्वं सिद्धमेव। ततश्च अनतिचय सूत्रस्य प्राप्ति अस्तेवेति बोध्यम अनुनासिकवताम त्रयाणाम सरः खयः इति ककारस्य द्वितीय खर रूपाणि भवन्ति। अनुस्वार बताम अनुस्वारस्य सरः खयः इति ककारस्य द्वितीय खर रूपाणि भवन्ति। किम अनुस्वार बताम अनुस्वारस्य सरः खयः इति ककारस्य द्वितीय द्वादश रूपाणि भवन्ति। एवं खट द्वादश अष्टादशानां अचोरहाभ्यां द्वे इत्यनेन तकारस्य द्वित्वे अयणोमयो द्वे वाच्ये इति वार्तिकेन द्वित्वे एकतम द्वितम त्रितम इति संकलनया चतुष्पञ्चाशत् एवं महासंकलनेन च अष्टोत्तरशतं रूपाणि जायन्ते संस्कृता इति शब्दस्य। किम अत्र यदि संदेहो जायते तदा पुनः जिज्ञासा